स्वरोपास्तुन्दपुष्टुङ्गो स्तुन्दो नभवस्तो त्वां महाघं घनाधिपतिं देवताभ्यो नमो नमः हिरण्यवर्णार्थकशोन्नाथकं महागणपतिं देवता अभिषेकार्थकं क्रियात् आधो निर्विघ्नपरिसमाप्यतेन श्रीमहाघं घनाधिपतिं देवताः कुमादिविलेपनचूर्णार्थकं निधार्याः ॐ नमो भक्तं कर्णये सुरासुदेवाः नमो ब्रह्मसुन्ददेवताभ्यो नमो नमः स्त्रङ्गत्तेनार्थम् अभिशान्तं श्रीमहापरिपादयात् महाघं गणाधिपतिं देवताभ्यो नमो नमः कुङ्कुमार्थविलेपनचूर्णार्थभिषेकार्थं समर्पयामि आधो निर्विघ्नपरिसमाप्यतेन गन्धोपचारणलङ्कारणार्थभिषेकार्थकं कुर्यात् श्रीगन्धं सन्धानार्थं दिव्यानां मनोहरं विलेपनसूरस्येष्टप्रेरिर्भवन्तो न भवन्तो त्वां महाघं गणाधिपतये नमो नमः गन्धोपचारणलङ्कारणार्थं समर्पयामि आधो निर्विघ्नपरिसमाप्यतेन भस्मधूलितात्तकस्नानात्तकं निधार्याः या प्रणीर्यात्तं देवताभ्यो नमो नमः परमेश्वरदेवतप्रीत्यत्तेन भस्मधूलितात्तकस्नानात्तकं त्वां महाघं गणाधिपतिं देवतार्पणमस्तु यथार्थं श्रीमहाघं गणाधिपतिं देवतप्रीत्यत्तेन त्तकं श्रीमहाघं गणाधिपतिं देवतार्पणमस्तु गजानन भगवान की जय। महागणपतिं देवताः